गजेन्द्रमोक्ष श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितम्। श्रीगजेन्द्र उवाच ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकम् पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्मात् परस्तं प्रपद्ये स्वयंभुवम् यः स्वात्मनिदं निजमार्ययार्पितं क्वचिद्विभातं क्वच तत्तिरोहितम् अविद्ददृक्साक्षभुजं तदीक्षते स आत्ममूलोऽवतमात् परात्परः कालेन पञ्चत्वमितेषु कृत्स्नसो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीदगहनं गभीरं यस्तस्य पारे विभिराजते विभुः न यस्य देवा ऋषयः पदं विदुर् जन्तुः पुनः कोऽर्हति गन्तुमीरितुम् यथा नटश्चाकृतिभिर्विचेष्टतो दूरत्ययानुक्रमणः समावतु दिग्दृक्षयो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमं व्रणं वने भूतात्मभूता सुहृदः समे गतिः न विद्यते यश्च न जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छते तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणाय भूतकारणाय सर्वागमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणाररिच्छन्न च दुष्णपाय तच्छोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि माद्रिक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरिकरुणाय नमो लयाय स्वांशेन सर्वतनुभृन्नमनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु शक्तेर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिस्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टागतिमाप्नुवन्ते किं त्वाशिशोरात्यपि देहमव्ययं करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो तस्य न कञ्चनार्थ
वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परं परेशमव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूर मनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन हल्व्या च कलया कृतः यथार्चिषोग्रे सवितुर्गभस्तयो निर्यान्ति संज्ञाचकृत्सरोषिषः तथा यतोऽयं गुणसम्प्रभाहो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्त्यतिर्यं न स्त्री न षण्डो न पुमान् जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयताश देशः जिजीविषेणाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्याः इच्छामि कालेन यस्य विप्लव तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मा मनजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनोऽयं प्रपश्यन्ति योगेशं तं नमोऽस्म्यहम् नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदित्रियाणामनवाप्नवर्तने नायं वेदसमात्मानं यक्षत्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम् एवं व्यवसितो बुद्ध्या समाधाय मनोहृदे जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितम् श्रीगजेन्द्र उवाच ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्तं प्रपद्ये स्वयंभुवम् यः स्वात्मनिदं निजमार्ययार्पितं क्वचिद्विभातं क्वच तत्तिरोहितम् अविद्ददृक्साक्षभुजं तदीक्षते स आत्ममूलोऽवतमात्परात्परः कालेन पञ्चत्वमितेषु कृत्स्नसो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीदगहनं गभीरं यस्तस्य पारे विविराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुम् यथा नटश्चाकृतिभिर्विचेष्टतो दूरत्ययानुक्रमणः समावतु दिग्दृक्षयो यश्च पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमं व्रणं वने भूतात्मभूता सुहृदः समे गतिः न विद्यते यश्च न जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छते तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता
नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणाय भूतकारणाय सर्वागमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणाररिच्छन्न चतुष्मपाय तच्छोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि माद्रिक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो लयाय स्वांशेन सर्वतनुभृन्नमनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु शक्तेर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिसृहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टागतिमाप्नुवन्ते किं त्वाशिशोरात्यपि देहमव्ययं करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो तस्य न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परं परेशमव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूर मनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन हल्व्या च कलया कृतः यथार्चिसोग्रे सवितुर्गभस्तयो निर्यान्ति संज्ञाचकृत्सरोषिषः तथा यतोऽयं गुणसम्प्रभाहो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्त्यतिर्यं न स्त्री न षण्डो न पुमान जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयताश देशः जिजीविषेणाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्याः इच्छामि कालेन यस्य विप्लव तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मा मनजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनोऽयं प्रपश्यन्ति योगेशं तं नमोऽस्म्यहम् नमो नमस्तुभ्यमस ह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदित्रियाणामनवाप्नवर्तने नायं वेदसमात्मानं यक्षत्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम् एवं व्यवसितो बुद्ध्या समाधाय मनोहृदे जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितम् श्रीगजेन्द्र उवाच ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकं
पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्मात् परस्तं प्रपद्ये स्वयंभुवम् यः स्वात्मनिदं निजमार्ययार्पितं क्वचिद्विभातं क्वच तत्तिरोहितम् अविद्दृक्साक्षभुजं तदीक्षते स आत्ममूलोऽवतमात्परात् परः कालेन पञ्चत्वमितेषु कृत्स्नसो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीदगहनं गभीरं यस्तस्य पारे विभिराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुं यथा नटश्चाकृतिभिर्विचेष्टतो दूरत्ययानुक्रमणः समावतु दिग्दृक्षयो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमं व्रणं वने भूतात्मभूता सुहृदः समे गतिः न विद्यते यश्च न जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छते तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय युक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणाय भूतकारणाय सर्वागमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणाररिच्छन्न च दुष्णपाय तच्छोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो लयाय स्वांशेन सर्वतनुभृन्नमनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु शक्तेर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिसृहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टागतिमाप्नुवन्ते किं त्वाशिशोरात्यपि देहमव्ययं करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो तश्च न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परं परेशमव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूर मनन्तमाद्यं परिपूर्णमीडे
यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन हल्व्या च कलया कृतः यथार्चिषोऽग्रे सवितुर्गभस्तयो निर्यान्ति संयात्सकृत्सरोषिषः तथा यतोऽयं गुणसम्प्रभाहो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्त्यतिर्यं न स्त्री न षण्डो न पुमान् जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयताश देशः जिजीविषेणाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्याः इच्छामि कालेन यस्य विप्लव तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मा मनजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनोऽयं प्रपश्यन्ति योगेशं तं नमोऽस्म्यहम् नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदित्रियाणामनवाप्नवर्तने नायं वेदसमात्मानं यक्षत्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम् एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितम् श्रीगजेन्द्र उवाच ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्मात् परस्तं प्रपद्ये स्वयंभुवम् यः स्वात्मनिदं निजमार्ययार्पितं क्वचिद्विभातं क्वच तत्तिरोहितम् अविद्ददृक्साक्षभुजं तदीक्षते स आत्ममूलोऽवतमात्परात् परः कालेन पञ्चत्वमितेषु कृत्स्नसु लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीदगहनं गभीरं यस्तस्य पारे विभिराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुम् यथा नटश्चाकृतिभिर्विचेष्टतो दूरत्ययानुक्रमणः समावतु दिग्दृक्षयो यश्च पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमं व्रणं वने भूतात्मभूता सुहृदः समे गतिः न विद्यते यश्च न जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छते तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः
सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदा भाषाय ते नमः। नमो नमस्तेऽखिलकारणाय निष्कारणाय भूतकारणाय सर्वागमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणाररिच्छन्न च दुष्णपाय तच्छोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि। माद्रिक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो लयाय स्वांशेन सर्वतनुभृन्नमनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते। आत्मात्मजाप्तगृहवित्तजनेषु शक्तेर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिस्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय। यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टागतिमाप्नुवन्ते किं त्वाशिशोरात्यपि देहमव्ययं करोतु मे दभ्रदयो विमोक्षणम्। एकान्तिनो तश्च न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः। अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः। तमक्षरं ब्रह्म परं परेशमव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूर मनन्तमाद्यं परिपूर्णमीडे। यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन हल्व्या च कलया कृतः। यथार्चिषोग्रे सवितुर्गभस्तयो निर्यान्ति संज्ञाचकृत्सरोषिषः तथा यतोऽयं गुणसम्प्रभाहो बुद्धिर्मनः खानि शरीरसर्गः। स वै न देवासुरमर्त्यतिर्यं न स्त्री न षण्डो न पुमान् जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयताश देशः। जिजीविषेणाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्याः। इच्छामि कालेन यस्य विप्लव तस्यात्मलोकावरणस्य मोक्षम्। सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मा मनजं ब्रह्म प्रणतोऽस्मि परं पदम्। योगरन्धितकर्माणो हृदि योगविभाविते योगिनोऽयं प्रपश्यन्ति योगेशं तं नमोऽस्म्यहम्। नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदित्रियाणामनवाप्नवर्तने। नायं वेदसमात्मानं यक्षत्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम्। एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितम्। श्रीगजेन्द्र उवाच ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि। यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्मात् परस्तं प्रपद्ये स्वयंभुवम्। यः स्वात्मनिदं निजमार्ययार्पितं क्वचिद्विभातं क्वच तत्तिरोहितं
अविद्दृक्साक्षभुजं तदीक्षते स आत्ममूलोऽवतमात्परात्परः कालेन पञ्चत्वमितेषु कृत्स्नसो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीदगहनं गभीरं यस्तस्य पारे विविराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुं यथा नटश्चाकृतिभिर्विचेष्टतो दूरत्ययानुक्रमणः समावतु दिग्दृक्षयो यश्च पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमं व्रणं वने भूतात्मभूता सुहृदः समे गतिः न विद्यते यश्च न जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छते तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणाय भूतकारणाय सर्वागमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणाररिच्छन्न च दुष्णपाय तच्छोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि माद्रिक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो लयाय स्वांशेन सर्वतनुभृन्नमनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु शक्तेर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिसृहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टागतिमाप्नुवन्ते किं त्वाशिशोरात्यपि देहमव्ययं करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो तस्य न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परं परेशमव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूर मनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन हल्व्या च कलया कृतः यथार्चिसोग्रे सवितुर्गभस्तयो निर्यान्ति संज्ञाचकृत्सरोषिषः तथा यतोऽयं गुणसम्प्रभाहो
बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्त्यतिर्यं न स्त्री न षण्डो न पुमान् जन्तुः नायं कुलः कर्म न सन्न चासन् निषेधशेषो जयताश देशः जिजीविषेणाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्याः इच्छामि कालेन यस्य विप्लव तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मा मनजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनोऽयं प्रपश्यन्ति योगेशं तं नमोऽस्म्यहम् नमो नमस्तुभ्यमस ह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदित्रियाणामनवाप्नवर्तने नायं वेदसमात्मानं यक्षत्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम् एवं व्यवसितो बुद्ध्या समाधाय मनोहृदे जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितम् श्रीगजेन्द्र उवाच ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्मात् परस्तं प्रपद्ये स्वयंभुवम् यः स्वात्मनिदं निजमार्ययार्पितं क्वचिद्विभातं क्वच तत्तिरोहितम् अविद्ददृक्साक्षभुजं तदीक्षते स आत्ममूलोऽवतमात्परात् परः कालेन पञ्चत्वमितेषु कृत्स्नसु लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीदगहनं गभीरं यस्तस्य पारे विभिराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुं यथा नटश्चाकृतिभिर्विचेष्टतो दूरत्ययानुक्रमणः समावतु दिग्दृक्षयो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमं व्रणं वने भूतात्मभूता सुहृदः समे गतिः न विद्यते यश्च न जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छते तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय युक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणाय भूतकारणाय सर्वागमान्माय महार्णवाय
नमोपवर्गाय परायणाय गुणाररिच्छन्न च दुष्णपाय तच्छोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि माद्रिक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो लयाय स्वांशेन सर्वतनुभृन्नमनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु शक्तेर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिसृहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टागतिमाप्नुवन्ते किं त्वाशिशोरात्यपि देहमव्ययं करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो तस्य न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परं परेशमव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूर मनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन हल्व्या च कलया कृतः यथार्चिषोग्रे सवितुर्गभस्तयो निर्यान्ति संयात्सकृत्सरोषिषः तथा यतोऽयं गुणसम्प्रभाहो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्त्यतिर्यं न स्त्री न षण्डो न पुमान् जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयताश देशः जिजीविषेणाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्याः इच्छामि कालेन यस्य विप्लव तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मा मनजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनोऽयं प्रपश्यन्ति योगेशं तं नमोऽस्म्यहम् नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदित्रियाणामनवाप्नवर्तने नायं वेदसमात्मानं यक्षत्याहं धिया हतम् तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम् एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितम् श्रीगजेन्द्र उवाच ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकम् पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्मात् परस्तं प्रपद्ये स्वयंभुवम् यः स्वात्मनिदं निजमार्ययार्पितं क्वचिद्विभातं क्वच तत्तिरोहितम् अविद्ददृक्साक्षभुजं तदीक्षते स आत्ममूलोऽवतमात्परात्परः कालेन पञ्चत्वमितेषु कृत्स्नसु लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीदगहनं गभीरं यस्तस्य पारे विभिराजते विभुः
न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुम् यथा नटश्चाकृतिभिर्विचेष्टतो दूरत्ययानुक्रमणः समावतु दिदृक्षयो यश्च पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमं व्रणं वने भूतात्मभूता सुहृदः समे गतिः न विद्यते यश्च न जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छते तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणाय भूतकारणाय सर्वागमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणाररिच्छन्न च दुष्णपाय तच्छोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि माद्रिक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरिकरुणाय नमो लयाय स्वांशेन सर्वतनुभृन्नमनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु शक्तेर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिसुरहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टागतिमाप्नुवन्ते किं त्वाशिशोरात्यपि देहमव्ययं करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो तश्च न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परं परेशमव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूर मनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन हल्व्या च कलया कृतः यथार्चिषोग्रे सवितुर्गभस्तयो निर्यान्ति संज्ञाचकृत्सरोषिषः तथा यतोऽयं गुणसम्प्रभाहो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्त्यतिर्यं न स्त्री न षण्डो न पुमान् जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयताश देशः जिजीविषेणाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्याः
इच्छामि कालेन्नयस्य विप्लव तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मा मनजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनोऽयं प्रपश्यन्ति योगेशं तं नमोऽस्म्यहम् नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदित्रियाणामनवाप्नवर्तने नायं वेदसमात्मानं यक्षत्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम् एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितम् श्रीगजेन्द्र उवाच ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्मात् परस्तं प्रपद्ये स्वयंभुवम् यः स्वात्मनिदं निजमार्ययार्पितं क्वचिद्विभातं क्वच तत्तिरोहितम् अविद्ददृक्साक्षभुजं तदीक्षते स आत्ममूलोऽवतमात्परात्परः कालेन पञ्चत्वमितेषु कृत्स्नसु लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीदगहनं गभीरं यस्तस्य पारे विविराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुम् यथा नटश्चाकृतिभिर्विचेष्टतो दूरत्ययानुक्रमणः समावतु दिग्दृक्षयो यश्च पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमं व्रणं वने भूतात्मभूता सुहृदः समे गतिः न विद्यते यश्च न जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छते तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणाय भूतकारणाय सर्वागमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणाररिच्छन्न च दुष्णपाय तच्छोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि माद्रिक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो लयाय
श्वांसेन सर्वतनुभृन्न मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते। आत्मात्मजाप्तगृहवित्तजनेषु शक्तेर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिसृहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय। यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टागतिमाप्नुवन्ते किं त्वाशिशोरात्यपि देहमव्ययं करोतु मे दभ्रदयो विमोक्षणम्। एकान्तिनो तस्य न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः। अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः। तमक्षरं ब्रह्म परं परेशमव्यक्तमाध्यात्मिकयोगगम्यम्। अतीन्द्रियं सूक्ष्ममिवातिदूर मनन्तमाद्यं परिपूर्णमीडे। यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन हल्व्या च कलया कृतः। यथार्चिषोग्रे सवितुर्गभस्तयो निर्यान्ति संज्ञाचकृत्सरोषिषः। तथा यतोऽयं गुणसम्प्रभाहो बुद्धिर्मनः खानि शरीरसर्गः। स वै न देवासुरमर्त्यतिर्यं न स्त्री न षण्डो न पुमान् जन्तुः। नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयताश देशः। जिजीविषेणाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्याः। इच्छामि कालेन यस्य विप्लव तस्यात्मलोकावरणस्य मोक्षम्। सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मा मनजं ब्रह्म प्रणतोऽस्मि परं पदम्। योगरन्धितकर्माणो हृदि योगविभाविते योगिनोऽयं प्रपश्यन्ति योगेशं तं नमोऽस्म्यहम्। नमो नमस्तुभ्यमस ह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदित्रियाणामनवाप्नवर्तने। नायं वेदसमात्मानं यक्षत्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम्। एवं व्यवसितो बुद्ध्या समाधाय मनोहृदे जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितम्। श्रीगजेन्द्र उवाच ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि। यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्मात् परस्तं प्रपद्ये स्वयंभुवम्। यः स्वात्मनिदं निजमार्ययार्पितं क्वचिद्विभातं क्वच तत्तिरोहितम्। अविद्ददृक्साक्षभुजं तदीक्षते स आत्ममूलोऽवतमात्परात् परः। कालेन पञ्चत्वमितेषु कृत्स्नसु लोकेषु पालेषु च सर्वहेतुषु। तमस्तदासीदगहनं गभीरं यस्तस्य पारे विभिराजते विभुः। न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुम्। यथा नटश्चाकृतिभिर्विचेष्टतो दूरत्ययानुक्रमणः समावतु। दिग्दृक्षयो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः। चरन्त्यलोकव्रतमं व्रणं वने
भूतात्मभूता सुहृदः समे गतिः न विद्यते यस्य न जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छते तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय युक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणाय भूतकारणाय सर्वागमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणाररिच्छन्न च दुष्णपाय तच्छोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि माद्रिक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरिकरुणाय नमो लयाय स्वांशेन सर्वतनुभृन्नमनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु शक्तेर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिसृहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टागतिमाप्नुवन्ते किं त्वाशिशोरात्यपि देहमव्ययं करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो तस्य न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परं परेशमव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूर मनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन हल्व्या च कलया कृतः यथार्चिषोग्रे सवितुर्गभस्तयो निर्यान्ति संयात्सकृत्सरोषिषः तथा यतोऽयं गुणसम्प्रभाहो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्त्यतिर्यं न स्त्री न षण्डो न पुमान् जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयताश देशः जिजीविषेणाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्याः इच्छामि कालेन यस्य विप्लव तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मा मनजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते
योगिनोऽयं प्रपश्यन्ति योगेशं तं नमोऽस्म्यहम्। नमो नमस्तुभ्यमस ह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदित्रियाणामनवाप्नवर्तने। नायं वेदसमात्मानं यक्षत्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम्। एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितम्। श्रीगजेन्द्र उवाच। ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि। यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्मात् परस्तं प्रपद्ये स्वयंभुवम्। यः स्वात्मनिदं निजमार्ययार्पितं क्वचिद्विभातं क्वच तत्तिरोहितम्। अविद्ददृक्साक्षभुजं तदीक्षते स आत्ममूलोऽवतमात्परात् परः। कालेन पञ्चत्वमितेषु कृत्स्नसु लोकेषु पालेषु च सर्वहेतुषु। तमस्तदासीदगहनं गभीरं यस्तस्य पारे विभिराजते विभुः। न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुम्। यथा नटश्चाकृतिभिर्विचेष्टतो दूरत्ययानुक्रमणः समावतु। दिदृक्षयो यश्च पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः। चरन्त्यलोकव्रतमं व्रणं वने भूतात्मभूता सुहृदः समे गतिः। न विद्यते यश्च न जन्म कर्म वा न नामरूपे गुणदोष एव वा। तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छते तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये। अरूपायोरुरूपाय नम आश्चर्यकर्मणे। नम आत्मप्रदीपाय साक्षिणे परमात्मने। नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता। नमः कैवल्यनाथाय निर्वाणसुखसंविदे। नमः शान्ताय घोराय मूढाय गुणधर्मिणे। निर्विशेषाय साम्याय नमो ज्ञानघनाय च। क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे। पुरुषायात्ममूलाय मूलप्रकृतये नमः। सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे। असताक्षाय योक्ताय सदाभासाय ते नमः। नमो नमस्तेऽखिलकारणाय निष्कारणाय भूतकारणाय सर्वागमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणाररिच्छन्न च दुष्णपाय तच्छोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि। मादृक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो लयाय। स्वांशेन सर्वतनुभृन्नमनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते। आत्मात्मजाप्तगृहवित्तजनेषु शक्तेर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिस्वहृदये परिभाविताय
ज्ञानात्मने भगवते नम ईश्वराय। यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टागतिमाप्नुवन्ते। किं त्वाशिशोरात्यपि देहमव्ययम् करोतु मे दभ्रदयो विमोक्षणम्। एकान्तिनो तस्य न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः। अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः। तमक्षरं ब्रह्म परं परेशमव्यक्तमाध्यात्मिकयोगगम्यम्। अतीन्द्रियं सूक्ष्ममिवातिदूरमनन्तमाद्यं परिपूर्णमीडे। यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन हल्व्या च कलया कृतः। यथार्चिषोग्रे सवितुर्गभस्तयो निर्यान्ति संयात्सकृत्सरोषिषः। तथा यतोऽयं गुणसम्प्रभाहो बुद्धिर्मनः खानि शरीरसर्गः। स वै न देवासुरमर्त्यतिर्यं न स्त्री न षण्डो न पुमान् जन्तुः। नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयताश देशः। जिजीविषेणाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्याः। इच्छामि कालेन यस्य विप्लव तस्यात्मलोकावरणस्य मोक्षम्। सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मा मनजं ब्रह्म प्रणतोऽस्मि परं पदम्। योगरन्धितकर्माणो हृदि योगविभाविते योगिनोऽयं प्रपश्यन्ति योगेशं तं नमोऽस्म्यहम्। नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदित्रियाणामनवाप्नवर्तने। नायं वेदसमात्मानं यक्षत्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम्। एवं व्यवसितो बुद्ध्या समाधाय मनोहृदे जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितम्। श्रीगजेन्द्र उवाच ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि। यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्मात् परस्तं प्रपद्ये स्वयंभुवम्। यः स्वात्मनिदं निजमार्ययार्पितं क्वचिद्विभातं क्वच तत्तिरोहितम्। अविद्ददृक्साक्षभुजं तदीक्षते स आत्ममूलोऽवतमात्परात्परः। कालेन पञ्चत्वमितेषु कृत्स्नसो लोकेषु पालेषु च सर्वहेतुषु। तमस्तदासीदगहनं गभीरं यस्तस्य पारे विविराजते विभुः। न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुम्। यथा नटश्चाकृतिभिर्विचेष्टतो दूरत्ययानुक्रमणः समावतु। दिदृक्षयो यश्च पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः। चरन्त्यलोकव्रतमं व्रणं वने भूतात्मभूता सुहृदः समे गतिः। न विद्यते यश्च न जन्म कर्म वा न नामरूपे गुणदोष एव वा। तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छते।
तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणाय भूतकारणाय सर्वागमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणाररिच्छन्न चतुष्मपाय तच्छोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि माद्रिक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो लयाय स्वांशेन सर्वतनुभृन्नमनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु शक्तेर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिसृहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टागतिमाप्नुवन्ते किं त्वाशिशोरात्यपि देहमव्ययं करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो तस्य न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परं परेशमव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूर मनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन हल्व्या च कलया कृतः यथार्चिसोग्रे सवितुर्गभस्तयो निर्यान्ति संज्ञाचकृत्सरोषिषः तथा यतोऽयं गुणसम्प्रभाहो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्त्यतिर्यं न स्त्री न षण्डो न पुमान् जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयताश देशः जिजीविषेणाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्याः इच्छामि कालेन यस्य विप्लव तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मा मनजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनोऽयं प्रपश्यन्ति योगेशं तं नमोऽस्म्यहम् नमो नमस्तुभ्यमस ह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदित्रियाणामनवाप्नवर्तने
नायं वेद स्वमात्मानं यक्षत्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम्। हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्ण हरे हरे।